हाँ, तर्हि एतं श्लोकम् उक्त्वा वयम् अग्रे गच्छामः। एतस्मिन् प्रकरणे अग्रिमः श्लोकः अन्तिमः श्लोकः। अस्माकम् एकं प्रकरणं चलति। किं प्रकरणं चलति इति मया पूर्वोक्तं। तत्र शब्दस्य नित्यता एव व्याकरणनिर्माणस्य हेतुः इति पूर्वं तदेव सर्वं तत्रैव। शब्दस्य नित्यता एव व्याकरणनिर्माणस्य हेतुः इति विषयः चलति 23 तः 29 पर्यन्तं। तर्हि वयम् इदानीम् एतां कारिकाम् उक्त्वा 29 अस्मिन् विषये अन्तिमकारिका अस्ति 29 इति, तत्र गच्छामः। इदानीम् एतां कारिकाम् एकवारं पठामः। नित्यत्वे कृतकत्वे वा नित्यत्वे कृतकत्वे वा तेषामादिर्न विद्यते तेषामादिर्न विद्यते प्राणिनामिव सा चैषा प्राणिनामिव सा व्यवस्था नित्यतुच्यते। व्यवस्था नित्यमुच्यते। अग्रिमा कारिका नानर्थिकामिमां कश्चित् व्यवस्थां कर्तुमर्हति। तस्मान्निबध्यते शिष्टैः साधुत्वविषया स्मृतिः। भवतां पुस्तके एतस्य विवरणस्य पूर्णं नास्ति। अहं चिन्तयामि एकः श्लोकः किञ्चित् पेजेस् गतमस्ति, सत्यं न? 29 कारिकानन्तरं पुनः साक्षात् 31 अस्ति। तत्र कारिकाद्वयं लुप्तम्। एवं करिष्यामि अहं, चिन्ता न करणीया। मम हस्ते तस्य पुस्तकमस्ति, एतस्य तत् टेक्स्ट् अस्ति। अहं तद् पेज् द्वयम् इत्युक्ते किं 49 एतत् 49 अस्ति, अनन्तरं 40 50 51 एतत् पेज् द्वयम् अहं स्कान् कृत्वा भवतां गणे स्थापयामि। इदानीम् अहं विवरणं करिष्यामि। भवन्तः यदा तत्र आवश्यकतानुसारं लिखित्वा अपि स्थापयितुं शक्नुवन्ति, चिन्ता न करणीया। अनन्तरं वर्गानन्तरम् अद्य रात्रौ वा श्वः वा अहं तत्र स्थापयामि। विषयः एवमस्ति। किञ्चित् अत्र व्याकरणस्य नियमद्वयम्, व्याकरणशास्त्रस्य प्रयोजनम् इति वयं वदामः, अथवा तत्र नियमद्वयं किमस्ति? नियमद्वयार्थं व्याकरणं। तत्र एकमस्ति साधुशब्दानामेव प्रयोगः कर्तव्यः, न असाधुशब्दानाम् इति एकः नियमः। एषः प्रयोगनियमः इति उच्यते। अस्य नाम अस्ति प्रयोगनियमः। इत्युक्ते साधून् एव प्रयुञ्जीत, न असाधून् इति प्रयोगनियमः। एषः प्रयोगनियमः इति उच्यते। अपरः शब्दः तु स्वरूपनियमः, साधुस्वरूपनियमः इति उच्यते। अर्थात् भवन्तः जानन्ति, यदि गौ इति शब्दः, गौ इति शब्दस्य गावि, गोणी, गोपातलिका इति बहवः अपभ्रंशाः सन्ति। तर्हि गवादयः एव साधवः,
न गाव्यादयः इति अपरः साधुस्वरूपनियमः। एतदस्ति तत्। गवादयः एव साधवः, न गाव्यादयः। गावी गोणी गोत गोपातलिका इति नास्ति। गौ गौ इत्येव साधु इति साधुस्वरूपनियमः। केषाञ्चन पक्षः तदेतद्द्वयमपि न नियन्तुं शक्यते इति एकः पक्षः। एतस्य नियन्त्रणं कर्तुं न शक्यते इति। तत्र कश्चन मतं, कस्यचित् मतमेतत्। भवती प्रेषितवती वा? गुड्, उत्तमं, योग्यम्। भवन्तः भवतां वाट्सप् मध्ये द्रष्टुं शक्नुवन्ति। मृणाल् तस्य सन्देशः अस्ति अत्र, गणे प्रेषितवती। अस्तु, तर्हि एवमस्ति, न तावत् साधूनेव प्रयुञ्जीत इति नियमसम्भवः शब्दप्रयोगफलस्य अर्थावबोधस्य असाधुभ्योऽपि सम्भवेन नियमस्य अनर्थकत्वात् इति। एतस्य अवतारिका किञ्चित् दीर्घा अस्ति। कारिकायाः अर्थः तावत् दीर्घः नास्ति, परन्तु अवतारिका दीर्घा अवतारिका अस्ति। किमर्थं वयं नियमान् कर्तुं न शक्नुमः इत्यस्य पूर्वपक्षः अस्ति एषः। अर्थात् आचार्यः एतस्याः कारिकायाः निर्माणे, रचनायाम् आचार्यस्य मनसि कः विचारः इति वस्तुतः इदानीं प्रतिपाद्यते। किमर्थं वयं वक्तुं न शक्नुमः, नियमं कर्तुं न शक्नुमः इति चेत्, तावत् साधूनेव प्रयुञ्जीत इति न नियमस्य सम्भवः। नियमं कर्तुं वयं न शक्नुमः। किमर्थं न शक्नुमः? शब्दप्रयोगफलस्य किमस्ति? शब्दप्रयोगस्य फलं किमस्ति? अर्थावबोधः। शब्दप्रयोगस्य फलं नाम अर्थावबोधः। तर्हि शब्दप्रयोगफलस्य अर्थावबोधस्य किं भवति? असाधुभ्यः अपि सम्भवेन नियमस्य अनर्थकत्वात्। तर्हि शब्दस्य अर्थबोधः इति साधुशब्दादपि भवति, असाधुशब्दादपि भवति। तर्हि नियमस्य कोऽपि लाभः नास्ति, अनर्थकता भवति। तेन कारणेन भवन्तः साधूनेव प्रयुञ्जीत न असाधून् इति प्रयोगनियमं कर्तुं भवन्तः न शक्नुवन्ति। कारणं साधुशब्दादपि अर्थबोधः भवति, असाधुशब्दः अपि भवति। पुनः अग्रे तस्य विवरणं करोति। एतत् टेक्स्ट् मध्ये अस्ति, भवन्तः द्रष्टुं शक्नुवन्ति सर्वम्। यदहं विवरणं करोमि तत् सर्वम् अत्र अस्ति। अनन्तरं ननु न शब्दोच्चारणं, तत्र किं भवति? न शब्दोच्चारणं किं भवति? अर्थावबोधायैव, किन्तु धर्मायापि इति भवन्तः वदन्ति। भवन्तः किं वदन्ति? शब्दस्य उच्चारणं केवलम् अर्थबोधाय न भवति, तस्य प्रयोजनं धर्मः अपि तस्य प्रयोजनम् अस्ति इति भवन्तः वदन्ति। किन्तु धर्माय अपि। तथा च नियमस्य अर्थावबोधे अनुपयोगे अपि धर्मे उपयोगो भविष्यति इति चेत् न, मूलासम्भवात्। भवन्तः वदन्ति तत्र किमस्ति? नियमस्य अर्थावबोधे अनुपयोगे अपि। अर्थावबोधाय नियमस्य किं भवति? तथा च नियमस्य अर्थावबोधे अनुपयोग। भवता नियमः कः? साधूनेव प्रयुञ्जीत न असाधून्। तस्य इदानीम् अर्थावबोधे उपयोगः एव नास्ति भवतां। तर्हि पुनः धर्मे उपयोगः भविष्यति इति न मूल असम्भवात्। तत्र मूलमेव न तिष्ठति तत्र। कारणम् अर्थबोधः इति मुख्यं प्रयोजनम्। अर्थबोधः तु साधुशब्दं विनापि भवति।
असाधुशब्देनापि अर्थबोधः तु भवति। भवन्तः वदन्ति धर्मप्रयोजनमस्ति इति। अरे अर्थस्य तत्र अर्थावबोधे अनुपयोगे पुनः धर्मः उपयोगो भविष्यति इति चेत् न। किमर्थं? मूल असम्भवात्। अनन्तरम् एवं किमर्थं मूल असम्भवात् इति? न तत्र प्रत्यक्षं मूलं तस्य धर्माधर्मयोः अप्रवृत्तेः, नापि व्याकरणस्मृतिकल्पितानि मूलं तेषां प्रतिपदं कल्पने अनन्तवाक्यपाठ असम्भवः। सुशब्दं प्रयुज्येत अनापशब्दमित्येवं रूपम् एकमेव वेदवाक्यं तु कल्पयितुम् अशक्यम्। तर्हि एवं किञ्चित् विवरणं दत्तं, तत् त्यजतु इदानीं। तत् पूर्णं विवरणं कर्तुं महान् समयः भवति। अहं केवलं तेषाम् आशयम् उक्तवान्। तर्हि तत्र साधुत्व स्वरूपनियमोऽपि न संभवति, अर्थात् उभयमपि न भवति। अर्थात् किं भवति? भवन्तः गवादयः साधवः एव न गाव्यादयः इति अपि कल्पयितुं न शक्यते। कारणं भवन्तः एकैकं शब्दं स्वीकृत्य तु प्रतिपदं कर्तुं भवन्तः न शक्नुवन्ति। व्याकरणस्मृतिकल्पितानि मूलं तेषां प्रतिपदं कल्पने अनन्तवाक्यपाठः असम्भवः। अर्थात् भवन्तः एकैकं शब्दं स्वीकृत्य वक्तुं शक्नुवन्ति वा एतदेतस्य स्वरूपम् एतदेतस्य स्वरूपम् इति? तत् कल्पयितुमपि न शक्यते। तर्हि साधुस्वरूपनियमः इत्यपि वस्तुतः न शक्यते, प्रयोगनियमः इत्यपि न शक्यते। तदेव अत एव न साधुत्वरूपनियमोऽपि अनन्तरं सम्भवति। श्रोत्रग्राह्यत्वरूपस्य वाचकत्वरूपस्य वा साधुत्वस्य असाधुशब्देष्वपि सत्त्वेन नियन्तुम् अशक्यत्वात् इति। अर्थात् तस्मात् इयम् अनर्थिका साधुत्व असाधुत्व व्यवस्था इति। अर्थात् एतस्य मूल आशयः उभयतापि न शक्यते। प्रयोगनियमोऽपि लाभाय न भवति, शब्दस्वरूपनियमः अपि लाभाय न भवति। तेन कारणेन भवतां या साधुत्वस्य असाधुत्वस्य व्यवस्था अस्ति, साधुत्व असाधुत्व व्यवस्था किं तद् वस्तुतः तस्य कोऽपि लाभः नास्ति इति एकं पक्षं पुरतः स्थापयित्वा साधुत्व असाधुत्व व्यवस्था निर्मूला इति किञ्चित् पक्षः। तस्मात् इयम् अनर्थिका साधुत्व असाधुत्व व्यवस्था इति। पश्यतु एतद् वाक्यं किं जगदीशः, एतद् वाक्यं पश्यतु। एतदेवम् एतस्य किं वदामः मूलम्, एतस्य वादस्य मूलम् एतदस्ति। अत एव न साधुत्वस्वरूपनियमोऽपि सम्भवति, श्रोत्रग्राह्यत्वरूपस्य वाचकत्वरूपस्य वा साधुत्वस्य असाधुशब्देष्वपि सत्त्वेन नियन्तुम् अशक्यत्वादिति कस्य खण्डनं? साधुस्वरूपनियमोऽपि न भवति इति उक्त्वा तस्मात् इतः पश्यतु, इयम् अनर्थिका किं साधुत्व असाधुत्व व्यवस्था इति। अर्थात् एषा या व्यवस्था अस्ति, साधुत्व असाधुत्व व्यवस्था अस्ति, सा व्यवस्था अनर्थिका अस्ति इति। अनर्थिका अस्ति इति पूर्वपक्षः। एतं पूर्वपक्षं मनसि निधाय आचार्यः एतां कारिकाम् उच्यते, वदति। नानर्थिकाम् इमां कश्चित् व्यवस्थां कर्तुमर्हति, तस्मात् निबध्यते शिष्टैः साधुत्वविषया स्मृतिः इति। न अनर्थिकाम् इमां कश्चित् व्यवस्थां कर्तुम् अर्हति, तस्मात् निबध्यते शिष्टैः साधुत्वविषया स्मृतिः इति। पदच्छेदः। अन्वयं पश्यामः। इमां व्यवस्थां शब्दः अर्थः त्रिपदः नित्यः इति एषा व्यवस्था। तदेव इमां व्यवस्थां। का व्यवस्था? व्याकरणशास्त्रस्य अस्माकं का व्यवस्था?
व्यवस्था एषा अस्ति नित्ये शब्दार्थसम्बन्धे इति वयं पूर्वम् उक्तवन्तः। नित्ये शब्दार्थसम्बन्धे इति वयम् इदानीं पूर्वम् अस्माभिः वयं शब्दस्य नित्यतां वयं प्रतिपादितवन्तः। सः विषयः, सा व्यवस्था। शब्दः नित्यः, अर्थः नित्यः, तयोः सम्बन्धः नित्यः इति एषा व्यवस्था। इमां व्यवस्थाम् अनर्थिकां कर्तुं कश्चित् न अर्हति। अर्थात् अनर्थिकां कर्तुम्, इमां व्यवस्थाम् अनर्थिकां कर्तुम् अर्थात् निष्प्रयोजनां कर्तुम्, अनर्थिका नाम व्यर्थम् इत्यर्थः। एषा व्यवस्था, व्याकरणशास्त्रस्य एषा व्यवस्था अनर्थिका अस्ति अथवा व्यर्था अस्ति इति कर्तुं कश्चित् न अर्हति, कोऽपि न शक्नोति इत्यर्थः। कर्तुं न अर्हति, कर्तुं न शक्नोति। किमर्थम् इत्युक्ते तत् कथं वयं वक्तुं शक्नुमः? अरे, सामान्यतः एकम् अर्थापत्तिनियमः अस्ति। प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते इति अस्ति। प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते। पश्यतु, इति प्रयोजनम् अनुद्दिश्य अग्रिम पेजस् भवतां पुस्तके स्यात्। इति न्यायात् मन्दस्यापि निष्प्रयोजने कर्मणि प्रवृत्त्या दर्शनेन। अरे, कोऽपि मतिमन्दः अपि निष्प्रयोजनं कार्यं न करोति इति लोके तथा न दृश्यते एव। कोऽपि वा भवतु मन्दः, सोऽपि किं मन्दस्यापि निष्प्रयोजने कर्मणि प्रवृत्ति अदर्शनेन सः कदापि निष्प्रयोजनकर्मणि कोऽपि मतिमन्दः अपि न प्रवर्तेत इत्यनुसृत्य यदि वयं चिन्तयामः तर्हि तस्मात् पाणिन्यादि आचार्याः एते महान्तः पण्डिताः एतादृशकार्यप्रवृत्तिं कुर्वन्ति वा? पाणिन्यादेः प्रवृत्तेः सुतरामसम्भव अनर्थिकां प्रवृत्तिं कुर्वन्ति वा पाणिन्यादयः आचार्याः? तेषाम् अन्यत् किमपि कार्यते मतिमन्दाः वा, मन्दबुद्धयः वा एवं कर्तुं? तर्हि तथा नास्ति। कारण मन्दोऽपि प्रयोजनम् अनुद्दिश्य न प्रवर्तते इति वयं जानीमः लोकव्यवहारात्। तर्हि पाणिन्यादेः तत्र प्रवृत्तिः एवं वक्तुं न शक्नुते किम् एतद् अनर्थिका अस्ति, अर्थात् व्यर्था अस्ति इति वक्तुं न शक्नोति। तस्मात् किमस्ति? तस्मात् किं साधुत्वबोधत्वं साधुत्वविषयकव्यवस्था अपेक्षिता। तस्मात् इत्युक्ते साधुत्वविषयकव्यवस्था अपेक्षिता, अत्यन्तम् अपेक्षिता अस्ति इति व्यवस्थायां प्रवृत्तिदर्शनात् सप्रयोजनत्वम्, अस्य प्रयोजनत्वं तस्याः अध्यवसीयते। तस्मात् शिष्टैः साधुत्वविषया स्मृतिः निबध्यते। तस्मात् इत्युक्ते अर्थात् एतस्य आवश्यकता अस्ति, साधुत्वव्यवस्था अपेक्षिता अस्ति इति कृत्वा तदेव तस्मात् इत्युक्ते साधुत्वबोधकव्यवस्था अपेक्षिता, आवश्यकी इति कृत्वा शिष्टैः, अत्र शिष्टैः इत्युक्ते आप्तैः मुनित्रयं, पाणिनि, पतञ्जलि, वात्कात्यायनः इति कात्यायनैः इति शिष्टैः साधुत्वविषया स्मृतिः, साधुत्वबोधक व्याकरणशास्त्रम्, विषया स्मृतिः, स्मृतिः इति अत्र आगमशास्त्रं, व्याकरणशास्त्रम् इति स्मृतिः। अत्र कीदृशव्याकरणशास्त्रं? साधुत्वविषया इति, साधुत्वप्रतिपादक शब्दसाधुत्वबोधकं व्याकरणशास्त्रम् इत्यर्थः। अर्थात् साधुत्वविषया स्मृतिः इत्युक्ते साधुत्वबोधकविषयं, साधुत्वबोधक साधकं
अथवा साधुत्वबोधक साधु शब्द साधुत्वबोधकं व्याकरणशास्त्रं निबध्यते निबन्धनं कृतमस्ति इत्यर्थः। निबध्यते निबध्यते इत्युक्ते निबध्यते निबध्यते इत्युक्ते क्रियते इत्यर्थः। एवं विषयः तत्र कृतः अस्ति इति कारणं तद् आवश्यकमेव अस्ति। शब्दव्यवहारार्थं शब्द कारण शब्दः नित्यः शब्दार्थः नित्यः इति व्याकरणशास्त्राध्ययनेनैव अवगन्तुं शक्नोति। शब्दव्यवहारं यः करोति तस्य कृते सः यदा यदा पश्यतु शब्दनित्यता नियमः नास्ति चेत् किं वयम् एकैकसमये वयम् एकैकशब्दस्य निर्माणं कुर्मः वा? तत्र अस्ति घटेन कार्यं करिष्यन् कुम्भकारकुलं गत्वा आह कुरु घटं कार्यमनेन करिष्यामि इति। तावद् शब्दान् प्रयुक्ष्यमाणः वैयाकरणकुलं गत्वा न आह कुरु शब्दान् अहं प्रयोगं करोमि इति। एतत् महाभाष्यस्य वाक्यं। कथमस्ति? यस्य घटेन कार्यमस्ति तर्हि सः कुम्भकारस्य गृहं गच्छति। कुम्भकारस्य गृहं गत्वा किं वदति? मम इदानीं जलाहरणकार्यं करणीयं, तर्हि मम एकस्य घटस्य निर्माणं कृत्वा ददातु इति वदति। तर्हि कुम्भकारः किं करोति? तस्मै एकस्य घटस्य निर्माणं कृत्वा ददाति। सः तत् स्वीकृत्य गत्वा तस्य कार्यं सम्पादयति। एवं शब्दस्य प्रयोगाय वैयाकरणस्य गृहं गत्वा न वदति मया एतस्य अर्थस्य कृते कश्चन शब्दः आवश्यकः, तत् निर्माणं कृत्वा ददातु। तर्हि वैयाकरणः तस्य शब्दस्य निर्माणं कृत्वा गच्छति, सः स्वकार्यं सम्पादयति। तथा तु नास्ति। तर्हि एकैकस्य कृते एकैकशब्दस्य निर्माणं कृत्वा कुलालः कुम्भकारः स्वगृहे उपविश्य घटनिर्माणं करोति इव वैयाकरणः स्वगृहे उपविश्य शब्दानां निर्माणं तु न करोति। तर्हि तत्र तेन कारणेन तत्र शब्दनित्यता इति तु भवत्येव। अन्यथा तु एकैकस्य कृते यत् घटस्य निर्माणं कृत्वा सः ददाति, घटस्य निर्माणं कृत्वा ददाति, सः तेन कार्यं सम्पादयति इव एकस्य कृते शब्दं कृत्वा ददाति, सः तत् शब्देन कार्यं सम्पादयति, अन्यस्य कृते अन्यशब्दः इति तु न भवति। तेन किं भवति? काचित् नित्यता अस्ति। अनन्तरं किमस्ति तत्र? ऋषीणामपि यत् ज्ञानं न क्षम्यतां किमस्ति तत्र तस्मात् निबध्यते शिष्टैः साधुत्वविषया स्मृतिः इति। तर्हि तत्र उच्चारणेन वा अनवगमनेन वा यदा यदा असाधुशब्दाः भाषायाम् आगन्तुं शक्नुवन्ति, तर्हि तान् विहाय तान् परिहृत्य साधुत्वबोधक व्याकरणशास्त्रं तादृशानाम् असाधुशब्दानां निवारणाय साधुत्व शब्दावबोधकं व्याकरणशास्त्रम् आवश्यकमस्ति इति अस्मत् मतम् इति उक्त्वा आचार्यः एतं विषयम् अत्र समापयति। किं व्याकरणस्य नित्यता एव शब्दस्य नित्यता एव व्याकरणप्रतिपादनस्य व्याकरणस्य किम् अस्ति किं किं वदामः तद् व्याकरणस्य हेतु व्याकरणनिर्माणस्य हेतु इति। नानर्थिकाम् इमां कश्चित् व्यवस्थां कर्तुमर्हति तस्मात् निबध्यते शिष्टैः साधुत्वविषया स्मृतिः इति एषा कारिका। कारिकाम् एकवारं पठित्वा वयम् अद्य अत्र समापयामः। अग्रिमविषयः अग्रिमे वर्गे सोमवासरे सायङ्काले पश्यामः। नानर्थिकाम् इमां कश्चित् व्यवस्थां कर्तुमर्हति तस्मात् निबध्यते शिष्टैः
साधुत्वविषया स्मृतिः। साधुत्वविषया साधुत्वविषया स्मृतिः। स्मृतिः। अस्तु, एषः विषयः अत्र 29th कारिका सः विषयः। व्याकरणनिर्माणस्य हेतुः शब्दनित्यता इति विषयः अत्र समाप्तः। इदानीं वयम् अग्रिमे सप्ताहे। अस्तु, शुभरात्रि। शुभरात्रि भो, शुभरात्रि। भवतां सर्वेषां स्वतन्त्रता दिवसस्य शुभाशयाः।